हरि ओम्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवदा सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमद्भुतं। यदोश्च धर्मशीलस्य नितरां मुनिसत्तम तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः। अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तराद। निवृत्ततर्षैरुपगीयमानाद् भवौषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येद विना पशुघ्नात्। पितामहा मे समरे मरञ्जयैर्देवव्रताद्यातिरथैस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्म यत्प्लवाः। द्रौण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्धानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गद आत्तचक्रो मादुश्च मे यः शरणं गदायाः। वीर्याणि तस्याखिल देहभाजामन्तर्बहिः पूरुषकालरूपैः प्रयच्छदो मृत्युमुदामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा संजातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोन्मधुपुर्यां च केशवः भ्रातरं चावधीत् कंसं माधुरदर्हणम्। देहं मानुषमाश्रित्य कति वर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सीत् पत्न्याः कत्यभवन् प्रभोः। एतदन्यच्च सर्वं मे मुनेः कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धधानाय विस्तृतं। नैषादिदुस्सहा क्षुन्मां त्यक्तोदमपि बाधते पिबन्धं त्वन्मुखाम्भोजच्युतं हरिकथामृतं। सूत उवाच एवं निशम्य भृगुनन्दनसाधुवादं वैयासिकिः स भगवानध विष्णुरातं प्रत्यच्च कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवतप्रधानः। श्रीशुक उवाच सम्यग् व्यवसिता बुद्धिस्तव राजर्षि सत्तम वासुदेवकथायां ते अज्जाता नैष्टिकीरतिः। वासुदेवकथा प्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतृंस्तत्पादसलिलं यथा भूमिर्दृप्तनृपव्याजदैत्यानीकशदायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ। गर्भूत्वाश्रुमुखी खिन्ना क्रन्दन्ती करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपधार्याध सह देवैस्तया सह जगामस्त्रिनयनस्थिरं क्षीरपयोनिधे। ब्रह्मा तदुपधार्याध सह देवैस्तया सह जगामस्त्रिनयनस्थिरं क्षीरपयोनिधेः। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपदस्ते समाहितः। गिरं समाधौ गगने समीरितां निशम्य वेदास्त्रिदशानुवाचः गां पौरुषीं मे शृणुतामराः पुनर्विधीयतामाशु तथैव माचिरं पुरैव पुंसावधृतो धराज्वरो भवद्भिरं शैर्यदुषूपजन्यतां। स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या च भयंश्चरेद्भुवि।
वसुदेवगृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेवकलानन्दः सहस्रवदनः स्वराट् अग्रदो भविता देवो हरेः प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुणांशेन कार्यार्थे सम्भविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महीं गीर्भिः स्वधाम परमं ययौ शूरसेनो यदुपतिर्मधुरामावसन् पुरीं माधुरान् शूरसेनांश्च विषयान् बुभुजे पुरा राजधानी ततः सा भूत्सर्वयादवभूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हिचिच्चौर्यर्वसुदेवः कृतोद्वः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत उग्रसेनसुतः कंसः सुप्रियचिकीर्षया रश्मीन् हयानां जग्राह रौक्मैः रथशदेव्रतः चतुश्शतं पारिबर्हं गजानां हेममालिनाम् अश्वानामयुधं सार्धं रथानां चतुर्षट्शतम् दासीनां सुकुमारीणां देशदेशमलं कृते दुहित्रे देवगः प्रादाद्यानि दुहितृवत्सलः शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावद्वरवद्धोः सुमङ्गलं पतिप्रग्रहिणं कंसमाभाक्ष्याः शरीरवा अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे बुध इत्युक्तः सक्खलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिः कजे ग्रहीत तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीयगुणशूरेर्भवान् भोजयशस्करः स कथं भगिनीं हन्याद स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मवदां वीरदेहेन सह जायते अद्य वाब्दशदान् वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देही कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः प्रजं तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलूकैवं देही कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो धावति दैवचोदितं मनोविकारात्मकुमाप पञ्चसु यतो धावति दैवचोदितं मनोविकारात्मकमाप पञ्चसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सह तेन जायते ज्योतिर्यथैवोदकपार्थिवेश्वदः समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्रोहमाचरेत् स तथाविधः आत्मनः क्षेममन्विच्छन् द्रोग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीमिमां त्वं दीनवत्सलः। श्रीशुक उवाच एवं ससामभिर्भेदैर्बोध्यमानोऽपि दारुणः नन्यवर्ततः कौरव्य पुरुषादाननो व्रतः एवं ससामभिर्भेदैर्बोध्यमानोऽपि दारुणः नन्यवर्तत कौरव्य पुरुषादाननो व्रतः निर्बन्धं तस्य तं ज्ञात्वा विजिन्यानगदुन्दुभिः प्राप्तं कालं प्रतिव्योढुमिदं तत्रान्वपद्यत मृत्युर्बुद्धिमदाप्योह्यो यावद्बुद्धिबलोदयं यद्यसौ न निवर्तेद नापराधोऽस्ति देहिनां
प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमां सुतामे यदि जायेरन्मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किं न स्याद्गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेद निवृत्तः पुनरापतेद अग्निर्यथा दारुवियोगयोगयोरदृष्टतोऽन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिर्बहुमानपुरस्सरम् प्रसन्नवदनां भोजो नृशंसं निरवत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणी पुत्रान् समर्पयिष्ये स्या यदस्ते भयमुत्थितम् श्रीशुक उवाच स्वसुर्वधान्निववृदे कंसस्तद्वाक्यसारविदं वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अधकाल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुषुवे चाष्टौ कन्यां चैवानुवत्सरम् कीर्तिमन्दं प्रथमजं कंसायानगदुन्दुभिः अर्पयामास कृच्छ्रेण सोऽनृताददिविह्वलः किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्याणां दुस्त्यजं किं वृद्धात्मनां दिष्टा समत्तं तच्छौरे सत्ये चैव व्यवस्थितं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीद प्रदियादु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमाद्युवयोर्गर्भान् मृत्युर्मे विहितः किल तथेदि सुतमादाय ययावानगदुन्दुभिः नाभ्यनन्दत तद्वाक्यमसदो विजिदात्मनः नन्दाध्याये व्रजे गोपायाश्चामीषां जयोषितः कृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः एतत् कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भारायमाणानां दैत्यानां च वधोद्यमं ऋषेर्विनिर्गमे कंसो यदुन्मत्वा सुरानिधि देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातं जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्ति ह्यसुतृपो लुब्धा राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः स व्यरुध्यत उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः हरि ओं तत्सद् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः।